सर्वेभ्यः नमस्काराः। सम्यक् श्रूयते वा? Am I audible? Dihan, can you confirm? आमण्ण श्रूयते। आम् महोदय। धन्यवादाः। येनाक्षरसमां नादमधिगं नमहेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः समस्ताज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। Vihan, can you confirm if the screen is visible? आम्। So first we will be revising the first pada and second pada once. Then we will start with the class. Those who would like to chant the first pada, kindly raise your hand. Okay, we'll start then. Narayan Swami Mahodaya. नमस्ते। अथ पाणिनीय सूत्रपाठे सप्तमाध्याये प्रथमपादः युगोरनाकौ आयनेयीनीय फटकचघां प्रत्ययादीनां झोन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङोरुट् वेत्तेर्विभाषा बहुलं छन्दसि अतोभिस ऐस् बहुलं छन्दसि नेदमदसोरकोः टाङ्गसिंहसामिनात् स्याः नेर्यः सर्वनाम्नस्मै नसिंह्योऽस्मात् स्मिनौ पूर्वादिभ्यो नवभ्यो वा जसषि औङ आपः नपुंसकाच्च जश्यसोऽसिः अट्टाभ्याौष। धन्यवादः। अपराजिता। अष्टाभ्य औष षड्भ्यो लुक् स्वमूर्नपुंसकात् अतोम् अदड्डतरादिभ्यः पञ्चभ्यः नेतराच्छन्दसि युष्मदस्मभ्यां नसोष् ङे प्रथमयोरं शसो न भ्यसोभ्यं पञ्चम्या अत् एकवचनस्य च साम आकम् आत औणलः तुह्योस्तातङाशिष्यन्यतरस्याम् विदेश्यतुर्वसुः समासेनैः पूर्वे क्तोल्यप् क्त्वापि छन्दसि सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्याया जालः अमोमश् लोपस्त आत्मनेपदेषु ध्वमोध्वात्। धन्यवादः। सन्दानपद्मातुः। लोपस्थ आत्मनेपदेशो ध्वमोध्वात् यजद्वैनमिति च तस्य तात तप्तनप्तनतनाश्च इदन्तोमसि त्वो यक् इष्ट्वीनमिति च स्नात्यादयश्च अज्जसेरसुक आज्जसेरसुक अश्वक्षीरवृषलवणनामात्मप्रीतोक्यचि आमि सर्वनाम्नः सुट् त्रेस्त्रयः ह्रस्वन
अस्वनद्यापो नुट् षट्चतुर्भ्यश्च श्रीग्रामण्योश्छन्दसि गोः पादान्ते इति तोनुं धातोः शे मुचादीनां मज्जिनशोर्जलि रदिजबेरचि नेट्यलिटि रधेः रबेरशब्लिटोः Alam bhaiya. लभेश। Alam. धन्यवादः महोदय। Anyone else who want to chant first pada? Prathama padam sattam epi chantiva. I'll give chance in the second pada. Those are not chanted first pada, or those are not got either 2 or more chances in the first pada. Any day. Very simple. नमस्ते हाँ। संख्या वदतु। एकषष्टितः रधिजभूरचि नेट्यलिटि रधेः रभेरशब्लिटोः लभेश्च आमो यि खल्गन्योः। Is it okay? Am I audible? Sure. I missed one sutra, that is one sutra was not audible. Upat prashamsayam upasargat khalganyoho na sudurbhyam kevalabhyam vibhashachannamudoho ugidacham sarvanamasthane dhatoho yujera samase नपुंसकस्य झलचः इकोचि विभक्तौ तृतीयादिषु भाषितपुंसकं पुंवद्गालवस्य अस्ति दधिसक्त्यज्ञामनोदात्तः छन्दस्यपि दृश्यते ईचद्विवचने नाभ्यस्ताच्छतुः वानपुंसकस्य आच्छीनद्योर्नुं शप्ष्यनोर्नित्यं सावनडुहः धन्यवादः महोदय। सम्यक्। Anyone else who would like to chant first pada? Pradeep Mहोदय। दृक्स्वतवसां छन्दसि दिव औद् पतिमत्युर्पृक्षामात् इतोत्सर्पनामस्थाने थोन्तः भस्यटेर्लोपः पुंसोऽसुं गोतोर्णित् नलुत्तमो वा सख्युरसम्बुद्धौ अनंसौ ऋदुशनस्पुरुदंसो नेहसां च त्रिज्वत्क्रोष्टुः स्त्रियां च विभाषा तृतीयादिष्वचि चतुरनडुहो रामुदात्तः संबुद्धौ रीत इद्धातोः उपदायाश्च उदोष्ट्वपूर्वस्य बहुलं छन्दसि युवोरष्टाभ्यो लोपो रदि शप्शनोर् उपदायास् त्रीणि इति पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः। सम्यक्। धन्यवादः। Those who have, I will lower everyone's hands. Those who have memorized first pada, raise your hand. I will ask in between.
Devavrata. महोदय. So I will ask in between. Yes, महोदय. You start from the beginning. Okay, महोदय. अथ पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः युवोरनाकौ आयने यीनि यः पाठः जघां प्रत्ययादीनां छोऽन्तः अदभ्यस्तात् 21st sutra. अष्टाभ्य औष षड्भ्यो लुक् स्वमोर्न नपुंसकात् अतोम् अदिडरादिभ्यः पञ्चभ्यः नेतराज्य Bahulan Chandasi. बहुलं छन्दसि युवोरष्टाभ्यो लोपोरधिसप्स्यनोरुपधाया स्त्रीणि इति Wait, पाणिनीय how many Bahulan Chandasi is there? Are there? 2 महोदय. Is it? Okay. Which is the second one? Second one comes in the last महोदय. First comes in 10th one. Till the 10th and 9th. 10th and 9th. 10th and 8th, sorry. Okay. Till both Bahulan Chandasi. बहुलं छन्दसि अतोऽपि साइस् बहुलं छन्दसि नेदमदसोरकोः टाङ्गसिंहसामिनात्स्याः ङेर्यः सर्वनाम्नस्मै Diva ङसिङ्ग्यो out. दिवावत् पथिमत्रिभुक्षामात् इतोत्सर्वनामस्थाने थोऽन्तः पश्यते Vibhaktau. महोदय. Vibhaktau. विभक्तौ विभाषा तृतीयादिष्वचे चतुरनडुहोरामुदात्तः हंसं बुद्धौ ऋतयिद्धातोः उपधायाश्च उदोष्ट्यपूर्वस्य बहुलं छन्दसि युवोरष्टाभ्यो लोपोरधिशप्स्यनोरुपधाया स्त्रीणि इति पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः. Wait, where did you go? Vibhaktau. After Vibhaktau, what did you tell? विभाषा तृतीयादिष्वचि. Mhm. Ikochi Vibhaktau. sorry महोदय. इकोचि विभक्तौ तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य अस्थिदधि सत्यक्ष्णामनमुदात्तः. Labheshcha. महोदय. Labheshcha. लभेश्च आङोयि उपात् प्रशंसायाम् उपसर्गात् खल्गन्योः असुदुर्भ्यां केवलाभ्यां विभाषा छिन्नमूलोः उगिदचां धन्यवादः. धन्यवादः महोदय. धन्यवादः. सम्यक् उक्तं. परम् इतोपि अभ्यासः करणीयः. More अस्तु महोदय. practice should be done. अस्तु महोदय. धन्यवादः. धन्यवादः. अरुण कुमार महोदय. आं महोदय. मस्जिनशोर्झलि. मस्जिनशोर्झलि युजेरसमासे मस्जिनशोर्झलि रधिजभोरचि नेट्यलिटि रधेः रभे अशप्लिटोः. पुनः रधिजभोरचि नेट्यलिटि रधेः रबेरशप्लिटोः लभेश्च आङ्गो इ उपाद प्रशंसायाम् उपसर्गात् खल्गन्योः न सुदुर्भ्यां केवलाभ्याम् इष्ट्वीनमिति च स्नात्व्यादयश्च अमोमश् अश्वक्षीर 81st सूत्र शप्ष्यणो नित्यं सावनडुहः दृक्स्ववस्वतवसाञ्छन्दसि दिव औत् पथिमथिरुभुक्षामात् इतो सर्वनाम स्थाने थोऽन्तः स्त्रियांच विभाषा तृतीयादिष्वचि चतुरनडुहोरामुदात्तः अंसं बुद्धौ रोतयिद्धातोः उपधाय गोः
पादान्ते इदितोनं धातोः इदितोनं धातोः शेमुचादीनां मस्जिनशोर्झलि रदिजभो रचि नेट्यलिटिरधेः रभेरश आकम् महोदय आकम् साम आकम् एकनिमिषं साम आकम् पञ्चम्या अत् एकवचनस्य च साम आकम् आत औ नलः आत औ नलः तुह्योस्तातङ्गाशिष्यन्यतरस्यां विदेशतुर्वसुः समासे नञ्च पूर्वे क्तोल्यप् समासे सुपां सुलुक् पूर्वसवर्णाच्छेय एकं तिक्तम् समासे त्वापि समासे नञ्च पूर्वे क्तोल्यप् त्वापि छन्दसि सुपां सुलुक् पूर्वसवर्णाच्छेया डाड्या या जालः अमोमश् अश्वक्षीरवृषलवणानाम् आत्मप्रीतौ क्यचि आमिसद्वनां झलचः नपुंसकस्य झलचः तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य एकं तिक्तम् नपुंसकस्य झलचः नपुंसकस्य झलचः एकनिमिषं महोदय नपुंसकस्य जलचः इकोचि विभक्तौ तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य धन्यवादः महोदय विद्या नमस्ते नमस्कारः so shall I ask in between yes भ्यसोभ्यं भ्यसोभ्यं पञ्चम्या अत् एकवचनस्य च साम आकम् आत औनलः तुह्योस्तातङ्गाशिष्यन्यतरस्यां विदेशचतुर्वसुः समासीनैर्पूर्वे त्वोल्यप् क्वापि छन्दसि सुपां श्रीग्रामण्योश्छन्दसि गोः पादान्ते इदितोनुं धातोः शेमुचादीनां मस्जिनशोर्झलि रधिझभोरचि सर्वनामस्थाने इतोत्सर्वनामस्थाने थोन्थः भस्यटेर्लोपः पुंसोऽसुं गोतोणित् okay any other sarvanamastane Is it there in any other place? He's asking. yes उगितचां सर्वनामस्थाने धातोः युजेर समासे नपुंसकस्य झलचः इकोचि विभक्तौ तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य तावनडुहः दृक्स्ववस्वतवसान् छन्दसि दिव औत् पतिमतृभुक्षामात् इतोत्सर्वनामस्थाने थोन्थः भस्यटेर्लोपः पुंसोऽसुं गोतोणि ऋज्वत्क्रोष्टुः स्त्रियाञ्च विभाषा तृतीयादिष्वचि चतुरनडुहोरामुदात्तः संबुद्धौ कृतैर्धातोः उपधायाश्च उदोष्ट्यपूर्वस्य रथेः लिटिरथेः नेट्यलिटिरथेः रभेरशब्लिटोः लभेश्च आङोयि
उपात् प्रशंसायाम् उपसर्गात् मसि खल्गन्यो मसि ताङसि ङसामि नास्याः न्येर्यः मसि इदन्तोमसि इदन्तोमसि त्वोयक् इष्ट्वीनमिति च स्नात्व्यादयश्च आज्यसेरसुक् अश्वक्षीरवृषलवणानामात्मप्रीतौ क्यचि आमि सर्वनामस्थुट् धन्यवादाः त्रयः अलम् धन्यवादाः समयमुक्त धन्यवादः नेक्स्ट अखिला भगिनी नमस्ते महोदय। नमस्कारः भगिनी स्टार्ट फ्रॉम बिगिनिंग यथा पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः इवोरनाकौ आयनेनीयः ढ घ छ घां प्रत्ययादीनां भूतः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङोरुट् वेत्तेर्विभाषा बहुलञ्छन्दसि अतोभिस ऐस् बहुलञ्छन्दसि 41st सूत्र 41st लोपस्त आत्मनेपदेषु ध्वमोध्वात् यजद्भैनमिति च तस्य अतोम् अदड्डतरादिभ्यः पञ्चभ्यः नेतराच्छन्दसि युष्मदस्मद्भ्याङ्गसोष् प्रथमयोरं शसोन भ्यसोभ्यं पञ्चम या अत एकवचनस्य च काम आकम् आत औ नलः तुह्योस्तातङ्गाशिष्यन्यतरस्यां विदेशतुर्वसुधनाश्च तप्तनप्तनधनाश्च इदन्तोमसि तुओयक् इष्पीनमिति च स्नात्व्यादयश्च आज्यसेरसुक् अश्वक्षीरवृषलवणानामात्मप्रीतौ प्रशंसायाम् उपात् प्रशंसायाम् उपसर्गात् खल्घञोः न सुदुर्भ्यां केवलाभ्यां विभाषा चिह्नमुलोः गिदचां सर्वनामस्थाने धातोः युजेरसमासे नपुंसकस्य झलचः इकोचि विभक्तौ तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य गोतोणित् नलुत्तमो वा सख्युरसंबुद्धौ अनंसौ मृदुषणस्फुरदं सोनेहसाञ्च तृज्वत्प्रोष्टुः स्त्रियाञ्च विभाषा तृतीयादिष्वचि चतुरनडुहोरामुदात्तः संबुद्धौ ऋतयिद्धातोः अलम् भगिनी धन्यवादाः सम्यक् धन्यवादः धन्यवादाः Oh, interesting. Srividya, can you unmute yourself again? Srividya? Namaste, Srividya. Sir is calling. So, if I tell any number, will you tell the sutra? Yes. Okay. 92.
सख्युरसम्बुद्धौ अरंसौ रुदुषणस्फुरुदंसो नेहसाञ्च तृज्वत्क्रोष्टुः 64. क्रियाञ्च 64. 6-4. 6-4. लभेश्च आङोयि उपात् प्रशंसायाम् उपसर्गात् खल्घन्योः न सुदुर्भ्यां केवलाभ्यां 48. विभाषात् 48. इष्ट्वीनमिति च Hmm. स्नात्व्यादयश्च आज्यसे रसुक् अश्वक्षीरवृषलवणानामात्मप्रीतौ Wait and listen. 25. Sir, please. 26. 25. 25. 25. अद्गतरादिभ्यः पञ्चभ्यः नेतराच्छन्दसि युष्मदस्मद्भ्याङ्गसोषि ञे प्रथमयोरं शसोनभ्यसोभ्यं पञ्चम्या अत् एकवचनस्य 77. च 77. 77. 77. ईतद्विवचने नाभ्यस्ताच्छतुः वानपुंसकस्य आच्छीनद्योर्नुं 96. शक्ष्यनोत् 96. 96. स्त्रियाञ्च विभाषा तृतीयादिष्वचि चतुरनडुहोरामुदात्तः संबुद्धौ अरुत धातोः उपधायाश्च उदोष्ट्यपूर्वस्य बहुलं छन्दसि युवोरष्टाभ्यो लोपो रधिशप्स्यनोरुपधायास्त्रीणि इति पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः. Uttam. Very well recited. Very well memorized. Uttam. Samyak. Samyuktam. Practice like this for all the rest of the padas also. Okay. Yeah, didn't hear, sir. Mahodaya did not Am I hear. audible now? Yeah. So well recited, well memorized, chant like this, memorize like this for the rest of the padas also. Save. I will do. I will do. Uttam. Samyak. धन्यवादाः. Okay. Now we will go for the second pada revision. Just give me a minute. We will chant, that is, we will have a round of teaching and then we will do one round or two rounds of practice. Vihanasti va? Amarnasmi. पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः. अथ पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः. अथ पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः. सिचिवृद्धिः परस्मैपदेषु सिचिवृद्धिः परस्मैपदेषु सिचिवृद्धिः परस्मैपदेषु अतोल्रान्तस्य अतोल्रान्तस्य वदव्रजहलन्तस्याचः वदव्रजहलन्तस्याचः नेटि ह्म्यन्तक्षणश्वसजागृणिष्म्येदिताम् ह्म्यन्तक्षणश्वसजागृणिष्वेदिताम् ऊर्णोतेर्पिभाषा
हलादेर्विभाषा पूर्णातेर्विभाषा अतो हलादेर्लघोः अतो हलादेर्लघोः अतो हलादेर्लघोः नेड्वशिकृति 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 तितुत्र तथसि सुसरकसेषु च तितुत्र तथसि सुसरकसेषु च तितुत्र तथसि सुसरकसेषु च एका च उपदेशेऽनुदात्तात् एकाच्च उपदेशेऽनुदात्तात् एकाच्च उपदेशेऽनुदात्तात् श्रुकः किति श्रियुकः किति सनिग्रहगुहोश्च सनिग्रहगुहोश्च कृसृभृवृस्तुद्रुसृश्रुवो लिटि कृसृभृवृस्तुद्रुसृश्रुवो लिटि कृसृभृवृस्तुद्रुसृश्रुवो लिटि. So in this sutra, the first four letters, aksharas, if you see, there is no ditsa there. There is krisribhrivri. Till there is no ditsa. After that, it is vristudrushru. So while chanting together, it becomes krisribhrivristudrushruvo liti. कृसृभृवस्तुद्रुसृश्रुवो लिटि कृसृभृवस्तुद्रुसृश्रुवो लिटि. पुनः कृसृभृवस्तुद्रुसृवो लिटि तुसृश्रुवो कृसृभृवस्तुद्रुसृश्रुवो लिटि. श्वीदितो निष्ठायाम् श्वीदितो निष्ठायाम् यस्य विभाषा आदितश्च विभाषा भावादिकर्मणोः शुद्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्टबाढानि शुद्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्टबाढानि शुद्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्टबाधानि बाढानि शुद्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्टबाढानि शुद्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्टबाढानि मन्थमनस्तमस्सक्ता विस्पष्टस्वरानायासभृशेषु मन्थमनस्तमस्सक्ता विस्पष्टस्वरानायासभृशेषु मन्थमनस्तमस्सक्ता विस्पष्टस्वरानायासभृशेषु शुद्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्टबाढानि मन्थमनस्तमस्सक्ता विस्पष्टस्वरानायासभृशेषु शुद्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्टबाढानि मन्थमनस्तमस्सक्ता विस्पष्टस्वरानायासभृशेषु शुद्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धफाण्टबाढानि मन्थमनस्तमस्सक्ता विस्पष्टस्वरानायासभृशेषु. तत् सर्वे कृपया if you can switch on your videos, it will be helpful so that we can observe if there is any difficulty in sessions. Kindly switch on your videos if possible, wherever possible. Continue.
धृषिषसि वैयात्ये धृषिषसि वैयात्ये धृषिषसि वैयात्ये दृढस्थूलबलयोः दृढस्थूलबलयोः प्रभौ परिवृढः प्रभौ परिवृढः कृच्छ्रगहनयोः कषः कृच्छ्रगहनयोः कषः घुषिरविशब्दने घुषिरविशब्दने अर्धे सन्निविभ्यः अर्धे सन्निविभ्यः अभेश्चाविदूर्ये अभेश्चाविदूर्ये नेरध्ययने वृत्तम् नेरध्ययने वृत्तम् वादान्तशान्तपूर्णदस्तस्पष्टच्छन्दज्ञप्ताः वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः ऋष्यमत्वरसङ्घुषास्वानाम् ऋष्यमत्वरसङ्घुषास्वनाम् ऋषेर्लोमसु हृषेर्लोमसु अपचितश्च अपचितश्च हृह्वरेश्छन्दसि हृह्वरेश्छन्दसि अपरिहृताश्च अपरिहृताश्च सोमेह्वरितः सोमेह्वरितः ग्रसितस्कभितस्तभितचत्तविकस्ताविशस्त्र ग्रसितस्कभितस्तभितोत्तभितचत्तविकस्ताविशस्त्र शंस्त्रशास्त्रतरुतरुतरुवरुतरुवरुत्रीः वरुत्रीः वरुत्रीः उज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च उज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च उज्ज्वलिति क्षरति क्षमति उज्ज्वलिति वमित्यमिति क्षरिति not क्षरति उज्ज्वलति क्षरिति उज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च ग्रसितस्कभितस्तभितोत्तभितचत्तविकस्ताविशस्त्र शास्त्रतरुतरुतरुवरुतरुवरुत्रीरुज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च ग्रसितस्कभितस्तभितोत्तभितचत्तविकस्ता विशस्त्र शंस्त्र शास्त्रतरुतरुतरुवरुत्रीरुज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च ग्रसितस्कभितस्तभितोत्तभितचत्तविकस्ता विशस्त्र शंस्त्र शास्त्रतरुतरुवरुत्रीरुज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च आर्धधातुकस्येड्वलादेः
आर्धधातुकस्य आर्धधातुकस्य स्नुक्रमोरात्मनेपदनिमित्ते स्नुक्रमोरनात्मनेपदनिमित्ते ग्रहो लिटि दीर्घः ग्रहो लिटि दीर्घः वृतो वा वृतो वा नलिङि नलिङि सिचि च परस्मैपदेषु सिचि च परस्मैपदेषु इत्सनिवा इत्सनिवा लिंसि चोरात्मनेपदेषु लिंसिचोरात्मनेपदेषु ऋतश्च संयोगादेः ऋतश्च संयोगादेः स्वरति सूति सूयति धूयोदितो वा स्वरति सूति सूयति धूमोदितो वा रथादिभ्यश्च रथादिभ्यश्च निरः कुशः निरः कुशः इण्निष्ठायाम् इण्निष्ठायाम् तीषसः लुभरुषरिषः तीषसः लुभरुषरिषः सनीवन्तर्धभ्रश्च दम्भु सनीवन्तर्धभ्रश्च श्रीश्रुयूर्णुभरज्ञपि सनाम् श्रीस्रुयूर्णुभरज्ञपि सनाम् श्रीस्रुयूर्णुभरज्ञपि सनाम् सनीवन्तर्धभ्रश्च दम्भुः श्रीस्रुयूर्णुभरज्ञपि सनाम् सनीवन्तर्धभ्रश्च दम्भुश्रीस्रुयूर्णुभरज्ञपि सनाम् सनीवन्तर्धभ्रश्च दम्भुश्रीस्रुयूर्णुभरज्ञपि सनाम् क्लिशक्त्वानिष्ठयोः ऊङश्च ऊङश्च वसति क्षुधोरिट् क्षुधोरिट् अञ्चेः पूजायाम् अंचेः पूजायाम् लुभो विमोहने लुभो विमोहने जृभ्रश्च्योक्त्वि जृभ्रश्च्योक्त्वि उदितो वा सेसिचिकृतश्रुतच्छ्रुतत्रिदनृतः सेसिचिकृतश्रुतच्छ्रुतत्रिदनृतः पुनः वदतु सेसिचिकृतश्रुतच्छ्रुतत्रिदनृतः गमेरिट् परस्मैपदेषु गमेरिट् परस्मैपदेषु न वृद्भ्यश्चतुर्भ्यः तासि च क्लृपः तासि च क्लृपः
अचस्तास्वत्थल्यनिटो नित्यम् अजस्तास्वत्थल्यनिटो नित्यम् अजस्तास्वत्थल्यनिटो नित्यम् धन्यवादाः स्नेहा अस्ति वा स्नेहा she has been dropped विहन् भवान् एव अनुवर्तक उपदेशे त्वतः उपदेशे त्वतः ऋतो भारद्वाजस्य ऋतो भारद्वाजस्य बभूथा ततन्थ जगृम्भववत्थेति निगमे बभूथा तथन्त जगृम्भववत्थेति निगमे बभूथा ततन्थ पुनः जगृम्भव एकक्षणं विहान् बभूथा ततन्थ ततन्थ इत्यत्र अन्तिमथकारः महाप्राणः बभूथा ततन्थ बभूथा ततन्थ जगृम्भववर्थेति निगमे बभूथा ततन्थ जगृम्भववर्थेति निगमे विभाषासृजिदृशोः विभाषासृजिदृशोः इडत्यत्यव्ययतीनाम् इडत्यर्थिव्ययतीनाम् वस्वेकाजाद्घसाम् वस्वेकाजाद्घसाम् विभाषागमहनविदविषाम् विभाषागमहनविदविषाम् सनिं ससनिवांसम् सनिं ससनिवांसम् ऋद्धनोस्ये ऋद्धनोस्ये अञ्जेस्तिचि अंजेस्सिचि स्तुसुधूभ्यः परस्मैपदेषु स्तुसुधूभ्यः यमरमनमातां सच्च यमरमनमातां सक्च स्मिपूङ्रञ्ज्वशां सनि स्मिपुंरञ्ज्वशां सनि किरश्च पञ्चभ्यः किरश्च पञ्चभ्यः रुदादिभ्यः सार्वधातुके रुदादिभ्यः ईशस्ते ईशस्से ईडजनोर्ध्वे च ईडजनोर्ध्वे च लिङ्गस्थलोपोऽनन्त्यस्य लिङ्गस्थलोपोऽनन्त्यस्य अतो येयः आतोङितः आनेमुक् आनेमुक् ईदासः ईदासः अष्टन आविभक्तौ अष्टन आविभक्तौ राजोहलि युष्मदस्मदोरनादेशे
द्वितीयायाञ्च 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 प्रथमायाश्च द्विवचने भाषायाम् प्रथमायाश्च द्विवचने भाषायां प्रथमायाश्च द्विवचने भाषायां पुनः वदतु प्रथमायाश्च द्विवचने तत्र भाषा याश्च इति श्रूयते याश्च शकारः प्रथमायाश्च द्विवचने भाषायां योचि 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 शेषे लोपः शेषे लोपः शेषे लोपः मपर्यन्तस्य मपर्यन्तस्य युवावौ द्विवचने युवावौ द्विवचने यूयवयौजसि यूयवयौजसि त्वाहौसौ त्वाहौसौ तुभ्यमह्यौ ङि तुभ्यमह्यौ ङि तव ममौ ङसि तव ममौ ङसि त्वमावेकवचने त्वमावेकवचने प्रत्ययोत्तरपदयोश्च प्रत्ययोत्तरपदयोश्च त्रिचतुरोस्त्रियान्तिसृचतसृ त्रिचतुरोस्त्रियां तिसृचतसृ त्रिचतुरोस्त्रियां त्रियान्तिसृचतसृ त्रियान्तिसृचतसृ अचिरऋतः अचिरऋतः जरायाजरसंज्ञतरस्याम् जरायाजरसंज्ञतरस्यां त्यदादीनामः त्यदादीनामः किमः कः किमः कः कुतिहोः कुतिहोः क्वाति क्वाति तदोस्तस्तावनन्त्ययोः तदोसस्सावनन्त्ययोः अदस औसुलोपश्च अदस औसुलोपश्च इदमोमः इदमोमः दश्च यस्सौ यस्सौ इदोय् पुंसि इदोयि पुंसि अनाप्यकः अनाप्यकः हलिलोपः हलिलोपः मृजेर्वृद्धिः मृजेर्वृद्धिः अचोञ्निति अचोञ्निति अत उपधायाः अत उपधायाः तद्धितेष्वचामादेः तद्धितेष्वचामादेः किति च सिचिप्रभाविट्सन्यचस्तास्त्वत् सिचिप्रभाविट्सनि इत्सन्यचस्तास्त्वत् सिचिप्रभाविट्सन्यचस्तावत्
अचस्तास्वत् अचस्तास्वत् छल्यनिटो नित्यमिस्तु सूत्र. So अचस्तास्वत्. सिचि प्रभावित्सन्यचस्तास्वत्. सिचि प्रभावित्सन्यचस्तास्वत् सिचि प्रभावित्सन्यचस्तावद् इत्सन्यचस्तास्वत्. सिचि प्रभावित्सन्यचस्तास्वत् सिचि प्रभावित्सन्यचस्तास्वद्. So here bhau it. So this becomes bhavit. So this is bhavit. Here sanyachas. So in the book, if you see, this is how it would have been given. Sichi prabhavit sanyachastastat. आतो जराया अष्टादश. आतो जराया अष्टादश आतो जराया अष्टादश. सिचि प्रभावित सन्यचस्तास्त्वदातो जराया अष्टादश. सिचि प्रभावित्सन्यचस्तास्वदातो जराया अष्टादश. सिचि प्रभावित्सन्यचस्तास्वदातो जराया अष्टादश. इति पाणिनीय सूत्रपाठे सप्तमाध्याये द्वितीयः पादः. इति पाणिनीय सूत्रपाठे सप्तमाध्याये द्वितीयः पादः. इति पाणिनीय सूत्रपाठे सप्तमाध्याये द्वितीयः पादः. धन्यवादः. सम्यक् उक्तम्. अस्मिन् द्वितीयपादे किञ्चित् क्लिष्टमस्ति. There's a little difficult in pronouncing the sutras. Kindly practice more here. Most probably we don't have time for chanting. If there are any questions, you can ask. Ravichandra Maurya, do you have a question? I have a question over there. Yes, Maurya. Somewhere, a full long form has become short form in the sentence. If you see number 34, Vishastra is the form. However, in sentence form, it has become Vishastra. Sorry. I think it is Vishastra only. I think this is that wrong. Cannot become short, no? Unless Correct. This is, I think, type mistake. Wait, I will hear to the audio. So here it is Vishastra only, not Vishastra. There's a mistake here. It is not Vishastra. Dirgha is not there. This should have been Rasva. You're right. So the Padapatam is wrong actually. Vakya Patam is correct. Vakya is correct. Vishastra. Okay. More like most Vikaranta Shabdam. Correct. Correct. You're right. Any other question, Maurya? धन्यवादाः. प्रदीप महोदय. अष्टादश सूत्रः महोदय. अत्र क्षुब्धस्वान्तध्वान्त लग्नं लिष्ट खलु. लग्नं लिष्ट. लग्नं मकारम् उच्चारणं करणीयं वा? लग्नं लिष्ट. आम्, मकारस्य उच्चारणमपि करणीयं. तस्य द्वित्वं नाम you have to stress a little. लग्नं लिष्ट. लग्नं लिष्ट. लग्नं लिष्ट. धन्यवादः. शारदा भगिनी, क्वेश्चन. Namaste, Mahodaya. I want to say something.
when you are asking the contestant to pronounce, you sometimes you are telling the number of Sutra Sankhya. Then I am able to follow. But sometimes you used to say, you ask them Prabho Paribrudha like that. Then it is Correct. I am finding difficult to get that sutra. So today, since they were only the two first, I showed the screen, but later, since they had memorized, I asked in between. So I asked like that. But usually we show the screen if it is a reading practice, and even if they are memorized. From my book itself, I am seeing, but it is I am finding difficult to find the number Sutra Sankhya. Okay. From where to follow, it is becoming very difficult for me, because they are youngsters and they are having good vision. They are memorizing very well. They are telling very hard, congratulations to them. But I am finding very difficult to follow that. Okay, then what I will do from next time is, whenever I ask in between, I will also tell the number. Sutra Sankhya also. Correct. Okay, I will correct that. Thank you. Dhanyawadaha. Arun Kumar Mahodaya. Arun Kumar Mahodaya, do you have a question? You are muted. Mahodaya, you are muted. Yeah. In Dvitva Prakarana, in Sayukta Akshara, the first Akshara is stressed. If it is Ra and Ha, the next Akshara of the Sayukta Akshara is stressed. If 3 Akshara comes, which one should be stressed? 3 Sayukta Akshara. If 3 are there, the first one. Okay. There are more rules to that, but for now we will not get into that. The first letter, just as a basic rule, let us think it as, if there is a Sayukta Akshara, the first letter will be Dvitva. That should be chanted as if there are 2 letters. There are 3 letters. Also, with the first one only. The first letter only. Correct. Okay. Say Matsyaha. Matsyaha. It is E, so it is stressed. Yes. Okay. So with this, we'll wind up today's class. Sarvebhyah dhanyavadaha. Sarvepi abhyasam kurvantu. Please practice properly. Let us meet in the next class. Sarvebhyah dhanyavadaha. येनाक्षरसमाम्नादमधिगं यमहेश्वरात् कृत्स्नौ व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. लोकाः समस्ताः सुखिनो भवन्तु. सर्वेभ्यः धन्यवादाः. राम राम.